तो नॉलेज आ गया। इसका ना पंडित राजन, भक्तियोग में जी, हैरिश कपाड़, दूसरों के साथ भक्तियोग में जी, ओम श्री कृष्ण परमात्मा ने नमः अत्र द्वादशोत्या यहाँ भक्तियोग Beijo. Já... भूतहिते रथाः क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ताहिकतिर्दुःखं देहमद्भिरवाप्यते अथ पञ्चदशोऽध्यायः पुरुषोत्तमप्राप्तियोगः श्रीभगवानुवाचा ऊर्ध्वमूलमतः शाकम् अश्वत्थं प्राहुरं व्ययं चन्द्रां श्रीयस्य पर्ण सन्तुष्ट सततं योगी यथात्मादृढनिश्चरीरं यदाप्नोति यच्चापि मतीश्वरः गृही द्वैतानि सह याति You are